भोजन के बड़े सब में रखे पड़े। 16 दूना 32, एक प्रेत वाला। हाँ, सुना, पहले पहले 16 पिंड होई। फिर एक बाद छठ श्राद्ध पूजा होई, फिर उत्तम कुर्सी होई, समझ गया? अब 12वां कल सर करे। మీరు జ్యూస్ పీతే మీరు तेरस्यां शुभ पुण्यतिथौ आज दिन भौममासरे नित्यानां, नीचे नाम बोलो दादा, नीचे नाम, नीचे नाम, नीचे नाम, नीचे नाम, नीचे नाम, আগে নিচে না পর্যন্ত। গোত্র, ଗୋତ୍ର, ଆପଣ ଯାହା রস্তি আনুছে তাঙ্কর নাম କୁହନ୍ତୁ। যাদের রস্তি আছে ওদের নাম বলো। আপনি লোক পিতার নাম বলো, বাবার নাম, গোত্র। गंगा पूजा महासंकल्प अंग प्रायश्चित जल तिल तर्पण अस्थि विसर्जन अस्थि पूजा कर्म उपरांत पिंडदान श्राद्ध कर्म संकल्प प्रतिज्ञा अहम करिष्ये। खाली ऊपर जाओ, दोनों अस्थि में डालिए, दोनों अस्थि, अस्थि कुछ ঢাল ভিতরে দাও, খাওয়া দেয় কুচটা ঘটির মধ্যে রাখেন, পুরো জিনিস দেন, পুরো ঘটির মধ্যে রাখেন। নমস্কার করো, বলো ওম, বলো ওম নমো দেব দেবায় শতকণ্ঠায় वेदसे रुद्राय चापहस्याय चक्रणे दण्डने नमः। सरस्वती च गायत्री वेदमाता गरीयसी संगधात्री भवे तत्र तीर्थपाप प्रणाशनी। नमो गंगे महागंगे महादेवस्य वल्लभे रहते त्वां महादेवी भागीरथी नमस्तुते नमस्तुभ्यं। शिवचूड विराजते सर्वत्राणि संपन्ने त्राहिणां शरणागतम् इदं फलं मया देवी अष्टापितं तस्तव तेन मे सफला पापतिर भवेतु जन्म जन्मनि जन्मयोर जन्म मध्ये त्रिवेणी तटे हेतफलम श्रीफल नारियल श्री त्रिवेणियम माधवम सोमम भारद्वाजम चबासुति वंदे अक्षयवटम शेषम प्रयागम तीर्थ नायकम तुमराजा तीर्थ में देहि तीर्थराज प्रयागराज नमस्तुते। श्री गंगा माता, श्री यमुना माता, सरस्वती माता, त्रिवेणी ने समस्त परिवार कल्याण शरीर आरोग्य निमित्त गंगा पूजा कर्म संकल्प प्रतिज्ञा। ओम एते गंधपुष्पो गुरु निर्भय नमो नमः। एते गंधपुष्पो प्रयाग तीर्थ वेणी माधव हनुमत देवताभ्यो नमो नमः। एते गंधपुष्पो श्री जगन्नाथ महाप्रभु देवताभ्यो नमो नमः। एते गंधपुष्पो प्रयाग तीर्थ भूमंडल समस्त देवता दिग्गई नमो नमः। एते गंधपुष्पो पितृ मातृ देवताभ्यो नमो ନମଃ। ନାର୍କେଲଟା ମାଥ ମଧ୍ୟ ଲଗାଅ, ନଡ଼ିଆ ମୁଣ୍ଡ ଉପରେ ଲଗାଇକିରି ମନ୍ତ୍ର କହ ଆଜ୍ଞା, ବୋଲ ଓମ୍। पापोऽहं पापकर्णाहं पापात्मा पापसंभव साहिनां पुण्डरीकाख्यं सर्वपापं हरोहरि कायिक वाचिक मानसिक ज्ञान श्रद्धिक सकल पाप दोष निवारण निमित्त त्रिवेणी तथे यह जन्म पूर्व जन्म पाप अपराध क्षमा निमित्तिक गंगा पूजा कर्म संकल्प प्रतिज्ञा महम करिष्ये। ନଡ଼ିଆ ତଳେ ଥାଉ ଆଜ୍ଞା, ଯୋଉ ଜାଗା ଧୂପ ଜଳୁଛି ତଳେ নারকেল নিচে রাখো দাদা। ডাইন হাতে পানি নিও, আপনি লোক নিবেন না, যারা অস্থি নিয়ে এসছে তারা। উড়িয়া বাবু, আপনি পয়তা চেঞ্জ করো। हमें गौरिया मठ में दिखवा ले। यहाँ से सामान गिरा, जब पानी बढ़ा था ना तो गौरिया मठ सामान गिरा ना हुआ तो नहीं सुपारी कितना 28 नंबर कमरा मुझसे है। बोलो ओम एतानि पुण्यानि दान काले त्रिवेणी तटे यान कानि च मापानि ब्रह्मपाण नमा देवी अस्ति परिशन शुद्ध्यर्थम मम मृतक प्राणी अस्ति देवताभ्यो नमो नमः। बूढ़ा अंगुल ଉପରେ, ବୁଢା ଆଙ୍ଗୁଳ ଅସ୍ଥି ଉପରେ, ଅସ୍ଥି ଉପରେ ପଟେ, ଦୁନୋ ଅସ୍ଥି ଉପରେ। ଯେତେ ଜିନିଷ ଦିଅନ୍ତୁ ସବୁ ଅସ୍ଥି ଉପରେ। ଫେର ହାତେ ପାଣି ନିଅନ୍ତୁ, ଫେର ହାତେ ପାଣି ନିଅନ୍ତୁ। मंत्र बोलो ओम पाद्यम नमः अर्घम नमः स्नान्यम समर्पयामि मम मृतक प्राणी अस्ति देवताभ्यो नमो नमः। केवल पुरुष लोग पानी नियंतु, स्त्री लोग नहीं। मंत्र बोलो, पुरुष लोग बोलो ओम यत फले कपिलादाने ज्येष्ठ पुत्र कनिष्ठ पुत्र मध्यम पुत्र स्नान्यम समर्पयामि अस्ति देवताभ्यो नमो नमः। तो चंदन। ପଟ୍ଟନାୟକ ବାବୁ, ଯେତେ ଜିନିଷ ଦିଅନ୍ତୁ ଦୁନ ଅସ୍ଥି ଉପରେ। बोलो ओम। दादा मंत्र बोलो ओम गंधद्वारा द्वादशाम चंदनम वंदते नित्यम मृतक प्राणी अस्ति देवताभ्यो नमो नमः। अस्ति ଉପରେ ଦିଅନ୍ତୁ। गंधद्वाराम द्वादशाम चंदनम वंदते नित्यम मृतक प्राणी अस्ति देवताभ्यो नमो। मंत्र बोलो ओम, बोलो अक्षतम चारिष्टम चास्तु समर्पयामि मम मृतक प्राणी अस्ति देवताभ्यो नमो नमः। अक्षतम चारिष्टम चास्तु समर्पयामि मम मृतक। पूरा हाथ खाली कर दियो तो आगे समर्पयामि अस्ति देवताभ्यो नमो नमः। बोलो ओम तंदुलाक्षतम समर्पयामि तिलोदकम मम मृतक प्राणी अस्ति देवताभ्यो नमो नमः। तंदुलाक्षतां समर्पयामि तिलोदकम मम मृतक प्राणी अस्ति देवताभ्यो नमो नमः। फिर मंत्र बोलिए ओम जौशी सोमदत्तम जवाक्षतां समर्पयामि मम मृतक प्राणी अस्ति देवताभ्यो नमो नमः। जौशी सोमदत्तम जवाक्षतां समर्पयामि अस्ति देवताभ्यो नमो नमः। बोलो ओम शर्करा नैवेद्यार्थे नैवेद्यम समर्पयामि मम मृतक प्राणी अस्ति देवताभ्यो नमो नमः। शर्करा नैवेद्यार्थे नैवेद्यम समर्पयामि अस्ति देवताभ्यो नमः। बोलो ओम सहस्रमूर्त सहस्पदार्थ मधुस्नानं दूधस्नानं दह्यस्नानं घृतस्नानं जलस्नानं पंचामृतं समर्पयामि अस्ति देवताभ्यो नमो नमः। सहस्रमूर्त सहस्पदार्थ मधुस्नानं दूधस्नानं दियन्तु पट्टनायक बाबू। सहस्रमूर्त सहस्पदार्थ मधुस्नानं दूधस्नानं दह्य। जल हते नियम तो टिक्के टिक्के पानी। मंत्र बोलो। ओम शुद्धोदकम जलम समर्पयामि अस्ति देवताभ्यो नमो नमः। नहीं, हल्दी दो, हल्दी। मंत्र बोलो। ओम गंधद्वारा दुआदृष्टं हरिद्रा चूर्णं समर्पयामि मम मितप्राणि अस्ति देवताभ्यो नमो नमः। गंधद्वारां दुआदृष्टं हरिद्रा चूर्णं समर्पयामि अस्ति देवताभ्यो नमो नमः। गुलाबी वाला, गुलाबी वाला और सफेद वाला बस। वर्णं समर्पयामि मम उतक्राणि अस्ति देवताभ्यो नमो नमः। कुङ्कुमाभरणं समर्पयामि अस्ति देवताभ्यो नमो नमः। फिर मंत्र बोलो। ओम परमल दिव्यम, परमल दिव्यम समर्पयामि मम मितप्राणि अस्ति देवताभ्यो नमो नमः। परमल दिव्यम समर्पयामि मम मृतप्राणि अस्ति देवता दियं तो ऊपर समर्पयामि अस्ति देवताभ्यो नमो नमः। बोल दो। ଆପଣ ଅସ୍ଥିଟା କାହାର ଆଗେ? ବାପା ଅଛନ୍ତି କहाँ ଘରେ? मंत्र बोलो। ओम माल्यादीन सुगंधीनि मालित्यादीन वैप्रभो मया हितानि पुष्पाणि पुष्पार्थे पुष्पं समर्पयामि मम मितप्राणि अस्ति देवताभ्यो नमो नमः। माल्यादीन सुगंधीनि मालित्यादीन वैप्रभो मया हितानि पुष्पाणि पुष्पार्थे समर्पयामि अस्तु देवताभ्यो नमः। বাম হাতে এমতি ঢাল নিয়ম তো দাদা, বাম হাতে ঘটি নে, বাম হাতে ঢাল নেই କରି ଦାହିନ ହାତେ କୁଶ କଣ୍ଟିନ୍ୟୁ ଏମିତି ଦୁନୋ ଅସ୍ଥି ଉପରେ ପାଣି ଦିଅ। ଆପଣ थोड़ा स्टार्ट करो। ओम पाद्यम नमः, नमो ओम पाद्यम नमः, नमः श्रान्यम समर्पयामि अस्ति देवताभ्यो नमो नमः। आचन्यम शुद्धाचन्यम व्रतकाचन्यम समर्पयामि अस्ति देवताभ्यो नमो नमः। सहस्रमूर्त सहस्पदार्थ मधुस्नानं दूधस्नानं दयस्नानं घृतस्नानं जलस्नानं पञ्चामृतं समर्पयामि अस्ति देवताभ्यो नमो नमः। ॐ स्वस्ति नमाचं स्वस्ति न इन्द्र शान्तिः पृथिवी शान्तिरापः वनस्पति यशो शान्तिः ब्रह्म शान्ति स्वर शान्तिरिद्रेव शान्तिः मम प्राणी अस्ति देवताभ्यो नमो नमः। हेलो। विष्णु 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 प्रजापति क्षेत्र त्रिवेणी तटे वैशाखमासे शुभेः कृष्णपक्ष तेरस्यां शुभ गुणतिथौ ନିଜେ ନାଁ କୁହନ୍ତୁ, ନିଜେ ନାମ ମାସେ जेजे नाम, जेजे माँ, रुक जाओ, इनको उड़िया में करा के फिर कराते हैं। जेजे माँ नाम, जेजे माँ को सासू ना ଯଦି ନାଇଁ ଜାନୁ ତ ଲକ୍ଷ୍ମୀ ସ୍ୱରୂପ, ଠିକ ଅଛି। ମାମୁଁ ଘର ଅଜା ନାମ, ଅଜାଙ୍କର ବାପା ନା ପର ଅଜା ନାମ ନାଇଁ ଜାଣୁଛି। ଗୋଟେ ମାମା, ଗୋଟେ ମାମା ମାତୁକୁଲ ପରାଜା ଯଥା ନାମ ବିଦ୍ୟୁତ ପରାଜା, ପରାଜାଙ୍କର ବାପା ନା ବିଦ୍ୟୁତ ପରାଜା ନା। बोलो मम पराजा क्रोधने शौच परे सततम ब्रह्मचारी भवतव्यम भवद विष्णु मया च। आप चुप रहिएगा, मत बोलना। बोलो मया च मम, पानी दीजिए आप, अपना मंत्र କୁହନ୍ତୁ। बोलो मया च मम पिता मम मृतक प्राणी पिता पर पिता विद्युत पर पिता मृतक प्राणी माता प्रमाता प्रमाता मृतक प्राणी विद्युत प्रमाता मृतक प्राणी यथानाम मम मातृकुल आजा पराजा विद्युत पराजा आई पराई विद्युत पराई मातामहो प्रमातामहो विद्युत प्रमातामहो मातामही प्रमातामही विद्युत प्रमातामही समस्त। पित्रादि पितृवंश मात्रादि मातृवंश मृतक प्राणी त्रिवेणी तटे ब्रह्मास्त्र सूर्यास्त्र देवास्त्र यमयास्त्र ऋषियास्त्र तिल जल तर्पण कर्म महम करिष्ये। बस उससे ढाल ভিতরে রাখেন, কুশটা ঘটি মধ্যে রাখেন, রাশি এমটি দিয়ে দিন তো, তিলটা পুরা এরকম দিয়ে দাও। समर्पयामि मम मृतप्राणि अस्ति पितृ तिल तर्पण पितृ मातृ देवताभ्यो नमो नमः। বাম হাতে ধূপ কাঠি নেন, পানি অস্থি দেবতাভ্যো নমো নমঃ। সামনে রেখে দেন, সামনে খুশি। नमस्कार करो, बोलो ओम नमो ब्रह्मन गौ ब्राह्मण जगद्दिचाय श्री कृष्णाय गोविंदाय नमो नमः। पापोहम पापकर्माहम पापात्मा पापसंभव त्रायणाम पुंडरीकाख्यम सर्वपापम हरोहरि। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात परब्रह्म तस्मै श्री गुरुवे नमो नमः। यावतस्ति मनुष्याणां गंगातो वे प्रतिष्ठति। जम्बुद्वीपे भरतखंडे आर्यावर्ते अंतर्दश्याम भागीरथ्याम पश्चिमे तीरे मटशपूर्व दिग्भागे विक्रमशके बौद्धावतारे नल नाम संवत्सरे मासानाम मासोतमे वैशाख मास शुभे कृष्ण पक्ष त्रयोदश्याम शुभ पुण्यतिथौ आज दिन भौमवासरे नित्यानाम নিজের নিজের নাম বলেন, গোত্র নিজের না কো আজ্ঞা গোত্র। নিজে না কন্তু গোত্র মানা মানা যে যে एतानि ज्ञानी दानकाले त्रिवेणी तटे मातृवंश मातृकुल माता मृतक प्राणी त्रिवेणी तटे अस्थि पूजा अस्थि विसर्जन मातृवंश मातृकुल पिंडदान श्राद्ध कर्म संकल्प प्रतिज्ञा अहम सब सब सब। चावल देखो यार। आसाम जाएंगे। बाप्पा ना को जी बाप्पा जी बाप्पूंकर बाप्पा मा सुन माना जे माना तंगुर सासू आजा ना को अजंगुर बाप्पा तंगुर बाप्पा ना आई ना को अंकुर सासू ना सरस्वती अंकुर सासू ना गोपरी ती गोया जीवे ना गोया जीवन मंत्र को दान काले त्रिवेणी तटे पित्रादि पितृवंश मात्रादि मातृवंश पितृकुल मातृकुल त्रिवेणी तटे गयावर्जन प्रथम वेदी गयावर्जन पिंडदान श्राद्ध कर्म संकल्प प्रतिज्ञा अहम करीश। पुरुषोत्तनम इदं श्राद्धम ऋषिकेशम सर्वतो दिशः सर्वतो दिशः। এইদিকে নমস্কার করো, মন্ত্র বলো ওম প্রাচ্যై নমঃ। এইদিকে নমস্কার মন্ত্র বলো ওম অবাচ্যై নমঃ। এইদিকে নমস্কার করো, মন্ত্র বলো ওম উত্তরাদি নমঃ। এইদিকে নমস্কার করো, মন্ত্র বলো ওম উদচ্যై নমঃ। ऊपर नमस्कार करो, मंत्र बोलो ओम ऊर्ध्वाय नमः। माता ऊपर नमस्कार करो, मंत्र बोलो श्राद्ध भूमय नमो नमः। श्राद्ध भूमय नमो नमः। सब चावल बाम हाथ माँ बाम हाथ बाम हाथ सबू चावल नहीं हो गया, बाम हाथ रखो, बाम हाथ दाहिने हाथे चावल नहीं हो तो विषय खाली विषय विषय বেশি। এরকম করে চাवलটা নেন। मंत्र बोलो ओम प्राच्यै नमः। দিয়ে দাও এই मंत्र बोलो ओम अवाच्यै नमः। मंत्र बोलो ओम उत्तरादि नमः। मंत्र बोलो ओम उदच्यै नमः। मंत्र बोलो ओम ऊर्ध्वाय नमः। सब चावल दाएं बोलो श्राद्ध भूमि नमो नमः। श्राद्ध भूमि नमो नमः। पत्र पे दिए दाও এরকম বুড়া বুড়া যার যার পয়সা আছে পয়সা আপনার বুক করো। বলো অযোধ্যা, মথুরা, মায়া, কাশী, কাঞ্চি, অবন্তিকা, পুরী দ্বারা वती चैव शब्दैचे मोक्ष दायकः मोक्ष दायकः मोक्ष दायकः। नमस्कार करो भगवान विष्णु जगन्नाथ महाप्रभु राखो खुशा से जल, एक एक पिंडी राखो खुशा से जल का। हाँ रखो। बाबार नाम बोलो गोत्र, माता ना कहतु आज्ञा गोत्र स्वरूप तस्मै। फिर पिंडी राखो खुशा से जल। दादुर नाम गोत्र, जीजे बाप्पा ना गोत्र। बोलो मम परपिता मृतक प्राणी एक पिंड प्रयाग क्षेत्र अमृत स्वरूप तस्मै। जेजे बापूंकर बापा ना गोत्र, दादुर बाबा ना। बोलो मम विद्युत पिता मृतक प्राणी एक पिंड प्रयाग क्षेत्र अमृत स्वरूप तस्मै। যার মা আছে পিন্ডি রাখবেন, যার মা মারা গিয়েছে পিন্ডি রাখবেন, যার মা মারা গিয়েছে আমি পিন্ড রাখুন। মা না করো, মা আছে না, মা না করো, মা না কম। पूज्य माता मृतक प्राणी एक पिंड प्रयाग क्षेत्र अमृत स्वरूप तस्मै। फिर पिंडी राखो हमें जे जे माना को पिंडी राखो। मार सासुरी नाम, ठाकुर मार सासुरी नाम गोत्र, মার শাশুড়ি জীবিত আছে? হ্যাঁ, বলবেন না। আপনার মার শাশুড়ি নাম গোত্র হলো মম প্রমাতা মৃতক প্রাণী পিণ্ড প্রয়াগ ক্ষেত্র অমৃতসর তস্मै। फिर पिंडी राखो। তার শাশুড়ি, তার শাশুড়ি जानी ना तो लक्ष्मी स्वरूप। बोलिए मम विद्युत माता मृतक प्राणी एक पिंड प्रयाग क्षेत्र यथानाम लक्ष्मी स्वरूपिणी तस्मै। अपने मार बाबा नाम बोलो गोत्र, मामू घर आ जाना। मार बाबा नाम बोलो मम मातृवंश आजा मृतक प्राणी एक पिंड प्रयाग क्षेत्र अमृत स्वरूप तस्मै। আজমকর বাপ্পা মায়ের বাবা হলো তার বাবা, আপনি রাখবেন না। মায়ের বাবা হলো তার বাবা, জানি না তো বিষ্ণু স্বরূপ। बोलो मम मातृवंश पराजा मृतक प्राणी एक पिंड प्रयाग क्षेत्र अमृत स्वरूप तस्मै। पिंड थोड़ा थोड़ा दूर रखो दादा, टच नहीं करना। बोले थाली। पिंड के दूर कर दो, टच नहीं करना। हाँ ये कुसा से सबाई पिंड पे जल दाও। कुसा से ओम पाँच आगे, कुसा से सबाई पिंड पे जल दो। ओम पाँच नमः नमः शुद्धोदकं जलं समर्पयामि। निमित्तक प्राणी पिंड देवताभ्यो नमो नमः। पाद्यं नमः, अर्घं नमः, स्नान्यं जलं समर्पयामि। निमित्तक प्राणी पिंड देवताभ्यो नमो नमः। हेलो सोमदत्तं तन्निराचितं समर्पयामि। लालं लालं सौभाग्य द्रव्यं परमल दिव्यं नैवेद्यं समर्पयामि। पित्रादि पितृवंश पितृकुल। मात्रादि मातृवंश मातृकुल मितक प्राणी त्रिवेणी जटे पिंड देवताभ्यो नमो नमः। आंटी सबै पिंडी प्रेता हो, एक एक सबै पिंडी। ओम अक्षतं चारिष्टं चास्तुजं दत्तं तन्दुलासितां समर्पयामि। पिंड देवताभ्यो नमो नमः। लालं गुलालं सौभाग्यं शोभाचन्दं परमल दिव्यं गन्धद्वारां दुराजस्यां समर्पयामि। मितक प्राणी पिंड देवताभ्यो नमो नमः। देव फल देव, फल देता हूँ आज। किस किस फल दे? सुगंधिनी मालित्यादि प्रभो मया हितादि पुष्पार्थे पुष्पं समर्पयामि। पित्रादि पितृवंश पितृकुल मात्रादि मातृवंश मातृकुल मितक प्राणी पिंड देवताभ्यो नमो नमः। ओम माल्यादि सुगंधिनी मात्यादि निबद्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिक्रीडां पिंड देवताभ्यो नमो नमः। नारायण पुष्पाणि गीता कालो भवाय च मितक प्राणी मध्यम नमः नमः समर्पयामि। प्राणी पिंड देवताभ्यो नमो नमः। समर्पयामि। प्राणी पिंड देवताभ्यो नमो नमः। समर्पयामि। प्राणी पिंड देवताभ्यो मंत्र बोलो। वनस्पति गंधद्वारा द्वादश्यां समर्पयामि। पित्रादि पितृवंश मात्रादि मातृवंश मितक्षाणि पिंड देवताभ्यो नमो नमः। सुब्बा माता के पिंड को आरती। ओम वनस्पति रसो धूपार्थे दुवर्गम गंधद्वारां द्वादश्यां समर्पयामि। मितक्षाणि पिंड देवताभ्यो नमो नमः। पूजा होगा, गंगा पूजा होगा, महासंकल्प होगा, अन्य वैसा सब लोग करवाओ। तिल तर्पण होगा, सत्यं कृत्वा छह पूजन होगा, पूजा का सामान या ब्राह्मण का दक्षिणा है, आज का खर्च है, अस्थि पूजा का सास का दक्षिणा है, गोदान, वस्त्रदान, पात्रदान, उत्तम दान धर्म करता है कोई 2500 एक है, मध्यम करता है 2100 एक है, किंचित करता है 1500 एक है। उसी पैसे में आपका ब्राह्मण का दक्षिणा, पूजा का सामान, खाद का खर्च, अस्थि पूजा का दक्षिणा, श्राद्ध का दक्षिणा, मंत्र बोलो माँ जो लाखों सब मंत्र बोलो ओम खुद कनिष्ठ करो, किंचित करो, खुद खुशी करो। उसमें मेरे पास इतना जाती है, मैं किसी को मात्रादि मातृवंश मितप्राणि पिंड देवताभ्यो नमो नमः। તમે फ्री रे करके ले जाओ। ट्रेन भाड़ा, ट्रेन भाड़ा सारा रेल मंत्री। माझी आंघोळ खाते। पिंडम दत्तम দত্তমে মস্তু। এরকম করো, যার করম করেছে তার শরীর বডি। हर आदमी के पास पैसा नहीं है, कुछ लोग गरीब ऐसे हुए। हमारे मठ में यात्री बरमपुर का ठहरा है, हम उसका एक दिन का पूरा दिन और रात का खाना फ्री कर दिया। 8 आदमी है। वो चाष का काम करता है, बरमपुर गंजाम डिस्ट्रिक्ट का है। वो हमको मालूम है बहुत गरीब है। उनका जाओ, तुम्हारा 15 मतलब 15 प्लेट खाना फ्री। पितृवंश मठ में विष्णु मठ में खाना खाओ, 70 रुपये का। प्रजापति क्षेत्र त्रिवेणी तटे वैशाख मास नरनाम संवत्सरे वैशाख मास शुभे कृष्ण पक्ष त्रयोदश्याम शुभ पुण्यतिथौ आज आज दिन होमवासरे नित्यानाम निजे निजे तुम्हारा 100 रुपया बचा रहा हूँ मैं, उधर जाता जो। যার যার কর্ম করেছে তার নাম করতে হবে। जल राखो, मंत्र बोलो ओम। हाँ, होएगा बात। एतानि पुण्यानि 4 दान काले 16 नंबर। माँ अपन भी कहानी बाहर करो। तुम भी बैठ जाओ बेटा, थोड़ा मोबाइल। मंगलम भगवान विष्णु मंगलम पुंडरीकाक्ष मंगलम तनो हरि सर्वमंगल मांगल्ये शिवे सर्वासाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। सर्वव्याधाभिनर्मुक्तो धन्धानि पुरुषो मतो मयि। ओम मंगलम भगवान विष्णु मंगलम पुंडरीकाक्ष मंगलम ध्वज मंगलम पुंडरीकाक्षम मंगलम तनो हरि। चावल मां जत्न करके बांधी दियो बेटा, संचार तोड़े रखी दियो तो पटना तो। नमस्कार करो समस्त जन, मंत्र बोलो ओम। यावत पिंड मनुष्याणां गंगा तोवे प्रतिष्ठति तावत वर्ष सहस्राणि सर्वलोक महीयते। चलो नहीं फूट जाएगा। पद्धती आला। ଚପଲ ପିନ୍ଧ ନା, ଚପଲ କି ଖୋଲିଲ ଭିତରେ ବାଜି ଅଛି। ହୁଁ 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 ଧରିକି ଏଠି ଠିଆ, ଏଇଠି ଧରି ଏଇଠି କାଟି ପଡ଼ିଯିବ ତାହେଲେ, ଦେଖିକି ଏଇଟା ଉଡ଼ିଯିବ। निकालना मुश्किल है, बस पर निकालने पर बस लग गए, पर निकालने तकलीफ है। हम भी अपना छाया लगा। आपका छाया लगा लो। ହଁ, ଦି ଜଣ ଠିଆ। ନମସ୍କାର, ନମସ୍କାର କର, ନମସ୍କାର କର। ହୁଁ। ପାଞ୍ଚଟା କହିଲା। ହୁଁ। କରିବାକୁ କହିଲା 5 ଗ୍ରାମକୁ 70 ଗ୍ରାମ। ଆଉ କେତେ ପାଟି କରୁଛନ୍ତି ଏଇଟା ରଖ। ମାନେ ମାମା ପକଉନାହାନ୍ତି, ମାମା ପକେଇଲେ ଦେଖିକି पका। एक पक्षी है वहाँ पे पीछे, खा रहा है वो। ଏଇଠି ଏଇଠି ଏଇଠି, ଏପଟେ ଏପଟେ ଏପଟେ, ସେ ଆଗରେ ଆଗରେ। ଏ ପରା ଉପରେ ଉପରେ ବସି ପଡ଼ନ୍ତି। ରଖିଦେବି ସବୁ ଖାଇବି। खाया कितना खाया? कितना खाया? इस गर्मी में ना उनका डाइजेशन ପାଣି ଭର୍ତ୍ତି କଲେ। हाँ, देख लेना नहीं। अब बताइए बाबा, आप कहाँ चले? उस पार चले? হ্যাঁ। वापस बोले, कितना उस पार जाना है अभी? ଗୋଟେ ଜିନିଷ ବାହାର କଲେଣି, ସେପଟେ ପାଣି କେତେ ଜଳ ଅଧିକ ଅଛି। नो एंट्री में आ गया, फिर भी नहीं आ पाए। ଆମେ ଏବେ ପଶି ଆସିଲି। ଗଙ୍ଗାଟା ସେ ନା ଗ୍ରୀନଟା ଥିଲା ନା? ସେଟା କଣ ଗୋଟେ ବୁଡି ଯାଇଛି। ଯୋଉଟା ମଇଳାଟା ଥିଲା। ସେଟା ଗୋଟେ କଣ ଆସିଛି। ଏଟା ଗୋଟେ କଣ ବୁଡିକି ରହିନି। कुछ डूबा हुआ है वहाँ पे। ପାଣି କମ୍ ଅଛି କିନ୍ତୁ। ଏଇ ଆମେ ଯୋଉ ଭାବିଲୁ ବେଶୀ ପାଣି।